ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिः हृदिवन्तौष्टूयमानोऽप्यगुणो विभृविजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कृदन्ते कृत्यप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। अस्मिन् अष्टमे पाठे तत्र सर्वादौ अस्माभिः ऋहलोर्ण्यत् इति सूत्रं पठितं। ऋवर्णान्तात् हलन्तात् च धातोः ण्यत् स्यात् इति सूत्रस्य अर्थः दृष्टः। कार्यं वर्ष्यम् इति उदाहरणं साधितं द्वयं। तदनन्तरं युग्यञ्च पत्रे इति साधितम् इति सूत्रं पठितं। युग्यमिति शब्दः अत्र णिदन्तः निपात्यते। तत्र क्यप् कुत्वं च निपात्यते इत्युक्तं। पत्रं वाहनं भवति, युग्यो गौः इति तत्र उदाहरणम् अस्माभिः दृष्टं। तदनन्तरम् अमावस्यदन्यतरस्याम् इति सूत्रं पठितं। तत्र अमोपपदात् वसेः अधिकरणे ण्यत् प्रत्ययः भवति सूत्रस्य अर्थः। वृद्धौ सत्यां पाक्षिकः ह्रस्वश्च एतेन सूत्रेण निपात्यते इति पठितम्। ततः अमासः वसतः अस्यां चन्द्रार्कौ इति अमावास्या इति रूपद्वयं दृष्टं। ततः ऋहलोर्ण्यत् सूत्रक्रमानुरोधेन सूत्रं पुनः अत्र स्मृतं। चजोः कुभिण्यतो इत्यनेन कुत्वं पाक्यम् इति रूपं तत्र साधितं। ततः पाणौ सृजेर्यद्वाच्यः इति वार्तिकम् अस्माभिः पठितं। तत्र पाण्युपपदे सृजधातोः ण्यत् प्रत्ययः भवति वार्तिकस्य अर्थः दृष्टः। ऋतुपदलक्षणस्य क्यपः अयम् अपवादः भवति इत्युक्तं। ऋतुपदः च क्लृबिश्रुतेः इत्यस्य इति भावः। पाणिभ्यां सृज्यते पाणिसर्ग्या रज्जुः इति तत्र पठितं। समवपूर्वाच्च इति वार्तिकान्तरं पठितं। सम अव इति उपसर्गद्वयपूर्वकत्वादपि ण्यत् प्रत्ययः सृजधातोः भवति। समवसर्ग्या इति उदाहरणं तत्र अस्माभिः दृष्टम्। ततः अग्रे नक्वादेः इति सूत्रं पठितं। क्वादेः धातोः चजोः कुत्वन्न इति सूत्रस्य अर्थः दृष्टः। गर्ज्यम् इति रूपं साधितं। ततः तत्र उक्तं वार्तिककारस्तु चजोः कुगण्यतोः इति सूत्रे निष्ठायां निटः इति पूरयित्वा नक्वादेः इत्यादिवृत्त्याचख्यौ तेन रज्जि तर्जि इत्यनयोः द्वयोः अपि अथवा एतादृशानां धातूनां तत्र कुत्वन्न भवति। अर्जितर्जि प्रभृतीनां कुत्वन्न भवति निष्ठायां सेट्त्वात्। ततः गुरुचुगुलुचुगुलुञ्चु प्रभृतीनां तु क्वादित्वेपि कुत्वं स्यादेव। सूत्रमते तु यद्यपि विपरीतं प्राप्तं तथापि यथोत्तरं मुनीनां प्रामाण्यम् इति वार्तिककारस्य मतं। शब्दानां साधने अतिव्याप्त्यव्यव्याप्तिदोषवारणाय अत्र साधितं नाम प्रामाण्यं स्वीकृतं। ततः अजिव्रज्योश्च कुत्वन्न समाजः परिव्राजः इति पठितं। ततः भुजन्युब्जौ पाण्युपतापयोः एतयोः एतौ निपातौ इत्युक्तं। भुज्यते अनेन इति भुजः पाणिः।
हलश्च इति घञ् न्युब्जन्ति अस्मिन् इति न्युब्जः उपतापो रोगः पाण्युपतापयोः किं भोगः समुद्गः इति नाम पाण्योपतापभिन्नार्थे भोगः समुद्गः इति रूपे भवतः इत्यपि अस्माभिः पठितम्। ततः प्रयाजानुयाजौ यज्ञाङ्गे इति सूत्रम् अस्माभिः पठितम्। एतौ निपात्येते यज्ञाङ्गे अथवा एतौ निपात्यौ यज्ञाङ्गे तदेव नाम कुत्वा भावः अत्र भवति। पञ्चप्रयाजाः त्रयोऽनुयाजाः इति पठितं। यज्ञाङ्गे किं प्रयागः अनुयागः ततः वञ्चेर्गतौ इति सूत्रं पठितं। कुत्वन्न इत्युक्तं वञ्च्यम् इति उदाहृतं। दरकृत्यन्तु वङ्क्यं काष्ठं कुटिलीकृतमित्यर्थः इति दृष्टम्। ततः ओक उचः के इति सूत्रं पठितम्। उचेर्गुणकुत्वे निपात्येते के परे तत्र ओकः शकुन्तवृषलौ इति उदाहरणं दृष्टम्। ओकः इति उदाहरणं युगपदलक्षणः कः गयासिद्धे अन्तोदात्तार्थमिदम् इति पठितम्। ततः ण्य आवश्यके इति सूत्रं पठितम्। आवश्यके अर्थे विहिते णे प्रत्यये परतः कुत्वन्न भवति इत्युक्तम्। अतः तत्र अवश्यपाच्यम् इति रूपम् अस्माभिः साधितम्। अवश्यम् इत्येतस्य तु तत्र लुम्पेदवश्यमः कृत्य इत्यादि भाष्यवाक्यं पुरस्कृत्य अस्माभिः मकारलोपः सद्यः अत्र चिन्तितः। तस्य पठनं तु स्फुटं काशिकायां कर्तुं शक्यते। भाष्ये उक्तः सः नियमः काशिकायाम् उक्तः वर्तते। कौमुद्यां दीक्षितः तद् वक्तुं विस्मृतवान् अस्ति। प्रौढमनोरमायां तु उक्तवान् अस्ति। अस्तु इति एतावान् विशेषः गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे अष्टमः पाठः कृदन्ते कृत्यप्रकरणस्य प्रवृत्तोऽभूत्। अधुना तावत् अस्मत्क्रमे कृदन्ते कृत्यप्रकरणस्यास्य नवमः पाठः आरब्धो भवति। तत्र अस्माभिः गतपाठस्य अन्ते काः व्याख्यापङ्क्तयः आसन् इति अपि एकवारं पठित्वैव अग्रे गच्छामः। व्रजियज्योश्च इत्यादि स्पष्टं वञ्चेर्गतौ कुत्वन्नेति शेषपूर्णमिदं चजोः कुभिण्यतोः इत्यतः कुग्रहणस्य न क्वादेः इत्यतो नेत्यस्य चानुवृत्तेरिति भावः अणि आवश्यके कुत्वन्नेति शेषपूर्णमिदम् आवश्यके अर्थे योऽण्यः तस्मिन् परे चजोः कुभिण्यतोः इति कुत्वन्नेत्यर्थः इति एतावत् पर्यन्तं वयं पठितवन्तः। अग्रे इदानीं सूत्रं पठनीयं वर्तते। व्याख्याता तत्र कथयति यजया च एवं नवमः च अयं पाठः आरब्धः भवति इत्युक्तमेव। यजया च मूलसूत्रं पश्यामश्चेत् यजया च रुच प्रवरचश्च यजया च रुच प्रवचर्चश्च एवं शुद्धमुच्चारणं सूत्रस्य। तत्र सूत्रे यजयाज रुच प्रवचर्चः इति पञ्चम्यन्तं पदं भवति। पञ्चमी विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। तत्र ण्य आवश्यके इत्यतः ण्ये इति सप्तम्यन्तम्
अनुवर्तते। किञ्च चजोः कुघ्ण्यतोः इत्यतः चजोः इति कु इति च अनुवर्तते। नक्वादेः इत्यतः न इति च अनुवर्तते। व्याख्याता किं कथयति पश्यामः। ण्ये कुत्वन्नेति शेषपूर्णमिदं मूले उक्तं खलु। ण्ये कुत्वन्न नाम कथयति अग्रे यज याच रुच प्रवच रुच रुच् येषां द्वन्द्वात् षष्ठी। सम्यक् समाहारद्वन्द्वः भवति। यज याच रुच प्रवचर्च तस्य यजराज रुच प्रवचर्चः एवं विग्रहः। कथयति येषां ण्ये परे चजोः कुघ्ण्यतोः इति कुत्वन्नेत्यर्थः। एवं खलु इत्यस्ति। उदाहरणानि प्रस्तूयन्ते। याज्यम् एवं खलु। तत्र ऋहलोर्ण्यत् इत्यनेन ण्यत् इति प्रत्ययः हलन्तलक्षणनिणितप्रत्ययः विधीयते। यज् य ण्य इत्यस्य णकारस्य इति संज्ञा भवति। णितः णकारस्य इति संज्ञा भवति। तकारोऽपि गच्छति। या इति अवशिष्यते। एवं खलु। अतः यज् य इदानीं प्रकृते चजोः कुघ्ण्यतोः इत्यनेन कुत्वं प्राप्तं तन्न भवति। ततः उपधा वृद्धौ च सत्यां केन अत उपधायाः इत्यनेन। एवं खलु। तत्र याज्यं याज्य इति रूपं सिद्धं भवति। विभक्तिकारे कृते याज्यम् इति च सिद्धं भवति। याच इत्येतस्य याच्यं रुचि इत्येतस्य च रोच्यं रुच प्रवच इत्येतस्य प्रवाच्यं प्रवचरपूर्वकः वच प्रवाच्यं प्रवाच्यं ग्रन्थविशेषः। प्रवाच्यं नाम ग्रन्थविशेषो भवति भावः। रुच इत्येतस्य मूले रुच अर्च्यम् इत्युक्तं। रुच ण्यत् सम्यक् लघुपदगुणः भवति। अर्च य कुत्वं प्राप्तं भवति तस्य निषेधः क्रियते। अर्च्यम् इति साध्यते। सम्यक् अग्रे कथयति ननु अर्च्यमित्यत्र कथं ण्यत् ऋदुपदाच्चाक्लुप् इति ऋदुपधत्वलक्षणस्य क्यपो ण्यदपवादत्वादित्य आह ऋदुपधत्वेऽपीति मूले उक्तं खलु। ऋदुपधत्वे अपि अत एव ज्ञापकात् ण्यत् इति। एवं खलु। नाम ण्ये कुत्वन्न भवति इत्युच्यते। अतः रुच् धातुः गृहीतः ऋदुपदः। इदानीं यदि रुच् इति ऋदुपदात् ण्यत् न भवति स्म एव अथवा न भवेदेव तर्हि प्रकृतसूत्रे रुच् धातोः ग्रहणं व्यर्थं खलु इति चेत् व्यर्थं सज्ञापयति यत् रुच् धातुः ऋदुपदः सन्नपि ण्यतमेव भजते। एतज्ज्ञापककारणादेव प्रकृते ण्यत् भवति। अन्यथा ऋदुपदाच्चाक्लुप् इत्यनेन अत्र ण्यदपवादः क्यप् प्राप्तः आसीत्। परन्तु अत्र ग्रहणसामर्थ्यात् क्यपं पुनरपि प्रबाध्य ण्यदेव प्रवर्तते इति भावः। ज्ञापकलब्धः अत्र अयं ण्यत् इति भावः। एवं किल। ततः अग्रे पश्यामः। त्यजेश्च इति कथयति। इदं वस्तुतः वार्तिकमस्ति। नाम त्यजधातोः अपि कुत्वनिषेधः वक्तव्यः ण्यति परतः।
त्याज्यम् इति, अन्यथा त्याग्यम् इति भवति स्म। अग्रे कथयति त्यजिपूज्योश्च इति काशिका। व्याख्याता कथयति णे कुत्वन्नेति शेषः। एवं खलु मानवः तत्र काशिकायां पूज्य पूजि इति धातुः अपि पूजि इति धातुरपि गृहीतः वर्तते कुत्वनिषेधे। एवं खलु अतः पूज्य इति रूपं तत्र सिद्धं भवति। अग्रे कथयति तत्र पूजैर्ग्रहणं चिन्त्यं भाष्य अनुक्तत्वात्। एवं खलु परन्तु पूजेः ग्रहणं चिन्त्यमिति कथयति तत्सत्यं, परन्तु ण्यतिपरतः पूजधातोः तत्र पूज्य इति यः प्रयोगः अस्ति सः कथं साधनीयः? पूज्य इति प्रयोगः वाङ्मये दृश्यते वा इति एकम् अनुसन्धानस्य चिन्तनं भवितुमर्हति। कोशान् यदि पश्यामः तर्हि अमरे अपि पूज्यशब्दः उक्तः वर्तते, परन्तु तत्र अर्हे कृत्यतृचश्च इति यत् भवति इति कथयति शब्दकल्पद्रुमकारः। अपि च तत्र मत्स्यपुराणादिषु प्रयोगाः अपि दृश्यन्ते। यो विद्यया तपसा जन्मना वा वृद्धः स पूज्यो भवति द्विजानाम् इत्यादिकं तत्र शब्दकल्पद्रुमकारः एव उदाहरति। तर्हि भाष्ये यदि न दृश्यते तर्हि पूज्यशब्दस्य प्रकारान्तरेण सिद्धिः अत्र अवगन्तव्या दीक्षितमतानुसारेण इति। सम्यक् इति अत्रत्यः अयं विशेषो भवति। समीचीनम्। ण्यत् प्रकरणे त्यजेरुपसङ्ख्यानम् इति भाष्यम् एवम् एतत् पठितमेव। ण्यत् प्रकरणे त्यजेः उपसङ्ख्यानं कर्तव्यं, तत्र पूजधातुः तु न दृश्यते इति भावः। अस्तु, इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः। अग्रे सूत्रं भवति कुत्वनिषेधप्रसङ्गे। एवं सत्यं कुत्वनिषेधविषयः एव अस्ति। वचो शब्दसंज्ञायाम् इत्यस्ति। वचः इति षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं वचः। सत्यं शब्दसंज्ञायामिति शब्दस्य संज्ञा शब्दसंज्ञा षष्ठी तत्पुरुषः शब्दसंज्ञायामिति तु सप्तम्यन्तं भवति। वचः अशब्दसंज्ञायां क्षन्तव्यः, न शब्दसंज्ञा अशब्दसंज्ञा, तस्याम् अशब्दसंज्ञायाम्। एवं खलु। तर्हि तत्र प्रकृते ण्य आवश्यके इत्यतः णि इति अनुवर्तते। त्यजोः कुघ्ण्यतोः इत्यतः त्यजोः कु इत्यनुवर्तते। न क्वादेः इत्यतः न इति च अनुवर्तते। सम्यक्। तत्र सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता कथयति वचधातोः ण्ये अथवा णे प्रत्यये परतः कुत्वन्न, वचधातोः कुत्वन्न भवति शब्दसंज्ञां वर्जयित्वा इत्यर्थः। एवं खलु। पश्यामः उदाहरणानि। आदौ वाच्यम् इति वस्त्विति शेषः।
वाच्यम् इति उदाहरणं खलु। वाच्यं वस्तु किं वस्तु यद्भवति विषयवस्तुविशेषः तादृशकथनपरकतया कुत्वं न भवति। वाच्यम् इति कुत्वाभावः निपात्यते। अग्रे व्याख्याता कथयति अशब्दसंज्ञायाम् इत्यस्य प्रयोजनमाह शब्दाख्यायां तु वाक्यमिति। एवं खलु। शब्दाख्या यत्र भवति शब्दविषयकं कथनं यत्र कर्तव्यं वर्तते तत्र तु कुत्वं भवत्येव, अतः वाक्यम् इति भवति। सम्यक्। इति भेदः वर्तते। तर्हि वाच्यं वस्तु अपि च वाक्यम् इत्यनयोः कश्चन अर्थगतः भेदः भवति। समीचीनं। व्याख्याता कथयति एकतिङ् वाक्यम् इति संज्ञाशब्दोऽयमिति भावः। खलु। वाक्यमिति संज्ञाशब्दः वर्तते। एकतिङ् वाक्यं नाम अवरतः एकः तिङ् यत्र भवति तद्वाक्यम् इति भवति। अतः सा काचित् संज्ञा वर्तते। अतः संज्ञायां गम्यमानायां प्रकृते अशब्दसंज्ञायाम् अपि च शब्दस्य संज्ञा अपेक्षिता अशब्दसंज्ञायां गम्यमानायां प्रकृते कुत्वं तत्र भवत्येव इति भावः। अग्रे व्याख्याता कथयति प्रवाच्यम् इत्यत्र तु ग्रन्थविशेषसंज्ञात्वेऽपि नायं कुत्वनिषेधस्य निषेधः यजयाच इत्यत्र प्रवच इति विशिष्योपादानात् नाम विशेषतया ग्रहणात् असंज्ञायाम् इत्यस्य पूर्ववद् वचेः अन्यत्र चरितार्थत्वात् एतदभिप्रायेण एव प्रवाच्यं ग्रन्थविशेष इत्युक्तं प्राक्। प्रवाच्यं ग्रन्थविशेषः इति तत्र तादृश उदाहरणकथने स्वारस्यम् अथवा रहस्यं वर्तते इति भावः। समीचीनम्। इति अयं कश्चन विशेषः एतत् सूत्रगतः भवति। ततः अग्रिमं सूत्रम् अधुना अस्माभिः पठ्यते। व्याख्याता कथयति प्रयोज्यनियोज्यौ। मूले पश्यामश्चेत् प्रयोज्यनियोज्यौ शक्यार्थे इत्यस्ति। तत्र प्रयोज्यश्च नियोज्यश्च प्रयोज्यनियोज्यौ इतरेतरयोगद्वन्द्वत्वात् प्रथमाविभक्तेः द्विवचनमत्र अवगन्तव्यम्। शक्यस्य अर्थः शक्यार्थः अथवा शक्यश्च नैव शक्यश्चासौ अर्थश्च शक्यार्थः तस्मिन् शक्यार्थे कर्मधारये ण्य आवश्यके इत्यतः ण्ये इति अनुवर्तते चयोः कु गण्यतो इत्यतः चयोः कु इति अपि च नक्वादेः इत्यतः न इति च अनुवर्तते। एवं किल। व्याख्याता कथयति शक्यार्थे ण्ये कुत्वा भावो निपात्यते क्व प्रयोज्य नियोज्य इत्यनयोः शब्दयोः। अग्रे कथयति शकिलिङ् च इति कृत्यानां शक्यार्थे अपि विहितत्वात् ण्यदन्तस्य शक्यार्थकत्वमपि शकिलिङ् च इति लकारार्थप्रकरणे पठितं खलु। शक्तौ लिङ् स्यात् इति। एवं खलु। अतः कृत्यानां शक्यार्थत्वमपि भवति इति भावः। अतः कृत्यानां शक्यार्थत्वं कुतः शकिलिङ् च इति स्मर्तव्यम्। तर्हि प्रयोक्तुं शक्यं प्रयोज्यः प्रौसरपूर्वात् युज धातोः ण्यति सति लघुपदगुणे सति कुत्वा भावे च सति प्रयोज्यः इति रूपं सिद्धं भवति। नियोक्तुं शक्यः नियोज्यः भृत्यः। अत्रापि नियुज् नियोसरपूर्वात् युज धातोः ण्यति सति शक्यार्थे गम्यमाने नाम तदेव अत्र तदेव शक्यार्थे एव तत्र कुत्वा भावः निपात्यते इति भावः। एवं खलु। शकिलिङ् च इति
कृत्यानां शक्यार्थत्वमपि भवति। भावकर्मार्थस्तु भवत्येव, शक्यार्थोऽपि भवति इति। एवं खलु, न कर्मार्थे सति शक्यार्थोऽपि भवति इति भावः। एवं खलु। ततः आम्, अस्मिन् सूत्रे एतावानेव विशेषः भवति। अग्रिमं सूत्रमधुना पठामः। भोज्यं भक्ष्ये। भोज्यम् इति प्रथमान्तं पदं भवति। भक्ष्ये सप्तम्यन्तं भवति। आवश्यक इत्यतः ण्ये इति अनुवर्तते, चजोः कुभिण्यतो इत्यतः चजोः इति अनुवर्तते, नक्वादः इत्यतः न इत्येतस्य च अनुवर्तनं भवति। व्याख्याता कथयति भक्ष्ये गम्ये ण्ये ण्ये परतः ण्येति परतः भुजः भुजेः कुत्वा भावो निपात्यते। सम्यक्। किं साधितं? भोज्यम् इत्येव साध्यते। भोज्यं तावदेव। लघुपदगुणः भवति, जकारस्य कुत्वा भावः निपात्यते तावदेव। भुजपालनाभ्यवहारयोः इति भावः। भक्ष्यार्थे एव इदं। भोग्यम् अन्यत् यद् भक्ष्यन्नास्ति तद् भोग्यं। नाम भक्ष्यभिन्नस्य यदा तत्र भोगः क्रियते तदा भोग्यम् इति वक्तव्यं। नाम इदं भोग्यम् अस्ति इत्युच्यते। भक्ष्यं तु इदं भोज्यम् अस्ति इत्युच्यते इति भावः। वार्तिकं पठ्यते। ण्यत् प्रकरणे लपिदभिभ्यां चेति वक्तव्यम्। एवं खलु। किं वक्तव्यम् इत्यपि स्पष्टता अपेक्षिता खलु। व्याख्यात्रा तु तत्र किमपि नोक्तम्। अर्थात् एतद्वार्तिकं ऋहलोर्णयत् इत्यत्र उच्यते। नाम ण्यत् प्रकरणे लप् अपि च दभ् अनयोः धातोः अपि तत्र आभ्यां धातुभ्यामपि णत् प्रकरण णित् इति प्रत्ययः वक्तव्यः इति भावः। एवं खलु। तेन उपधः वृद्धौ सत्यां लाप्यं दाभ्यं लाप्यं दाभ्य इत्यादयः प्रयोगाः पठ्यन्ते। अग्रे मूले उच्यते दभिः धातुषु अपठितोऽपि वार्तिकबलात् स्वीकार्यः इति। तर्हि दभि इति धातुपाठे धातुः नास्ति, सत्यं सत्यम्। अतः वार्तिकबलादेव अस्य धातुत्वं ग्राह्यं। दाभ्यः इति भावकर्मणोः अर्थयोः अनयोः। अन्यथा पोरदुपधात् भवति खलु। लभ लप् पवर्गान्तः अदुपतः, दभ इत्यपवर्गान्तः अदुपतः, अतः पोरदुपधात् इत्यनेन यत् स्यात्, लभ्यं दभ्यम् इति स्यात्। अत्र णित् प्रकरणे अनयोः अपि पाठः कर्तव्यः इति। लभ्यम् इति तु भवति एव, परन्तु तस्य साधनाय कदाचित् युक्त्यन्तरम् आश्रितं स्यात्। समीचीनम् इति कश्चन विशेषः अत्र अस्मिन् सूत्रे अस्माभिः दृष्टः। इदानीं वयम् अग्रिमं सूत्रं पठिष्यामः। व्याख्याता अग्रिमसूत्रे प्रवेशात् पूर्वं कथयति किम् इति प्रासङ्गिकम् अथ प्रकृतं। नाम इति प्रसङ्गवशात् मध्ये नाम ण्यतः कारणात् तत्सम्बद्धं कुत्वं तत्सम्बद्धं कुत्वनिषेधं च वयम् अत्र पठितवन्तः। तत्सर्वम् इदं प्रासङ्गिकं भवति, प्रसङ्गवशात् उपस्थितम् इति। अथ प्रकृतं नाम इदानीं पुनः प्रकृतमनुसरति। अर्थात् मुख्यतया प्रकृते किं प्रचलद्वर्तते इति चेत् मुख्यतया प्रकृते कृत्यप्रत्ययानां चर्चा जायमाना अस्ति। अतः तामेव चर्चाम् इदानीं मुख्यतया अग्रे कुर्वन्नस्ति ग्रन्थकारः इति भावः। समीचीनम्। इदानीम् अग्रे
अथ प्रकृतम् इत्यत्रैव इदं वार्तिकं पठितं खलु किं लपितभिभ्यां चेति वार्तिकमिदं बृहलोर्णचि इति सूत्रस्थं पौरदुब्धाति प्राप्तसेणदपवादस्येण यतोपवादः तत् पठितं तत् अस्माभिः व्याख्यातमेव अस्तु सूत्रम् अग्रिमम् अनुसरामः अग्रे सूत्रं भवति ओरावश्यके इति 25-शततमम् इदं सूत्रं भवति तत्र ओः इति पञ्चम्यन्तं पञ्चमीविभक्तेः एकवचनान्तं रूपं भवति आवश्यके इति सप्तम्यन्तं सप्तमीविभक्तेः एकवचनान्तम् इदं रूपं भवति सम्यक् रुहलोर्णित् इत्यतः णित् इत्यनुवर्तते धातोः प्रत्ययः परश्च एतच्च सर्वमत्र सम्बध्यते तत्र तदन्तविधिना अर्थः लभ्यते मूले द्रष्टुम् उवर्णान्तात् धातोः ण्यत् स्यात् अवश्यं भावे द्योत्ये इत्युच्यते एवं खलु उवर्णान्तः कश्चन धातुः यदि भवति तर्हि अवश्यं भावे द्योत्ये अवश्यं भावार्थे गम्यमाने धातोः णित् इति प्रत्ययः भवति उदाह्रियते लाव्यं पाव्यं लूञ्छेदने धातुः भवति उवर्णान्तः अस्ति ओः इत्यत्र तपरकरणं नास्ति इति कृत्वा दीर्घस्यापि ग्रहणमत्र ग्रहणकशास्त्रबलात् भवति पाव्यं पू इति पूञपवने एवं खलु अत्र ण्यति वृद्धिः भवति वान्तो इ प्रत्ययेन आयादेशः भवति इति अवादेशः भवति तदेव व्याख्याता कथयन्नस्ति लाभ्यं पाव्यमिति अचोण्यणिति वृद्धौ वान्तो इत्यवादेशः वान्तो इ प्रत्यये इत्यनेन प्रकृते अवादेशो भवति इति भावः सम्यक् इति एतावानेव विशेषः प्रकृते अस्ति अग्रिमं सूत्रं पश्यामः व्याख्याता इङ्गितं करोति आसूयुवपि मूले पश्यामश्चेत् आसूयुवपिरपित्रपि च मश्च एवं खलु अस्य पदपरिचयम् आदौ प्राप्नुमः तत्र आसूयुवपि त्रपिचम् एवं सत्यम् अत्र प्रकृते समाहारः भवति नाम आसूयुवपिरपित्रपि चमः इति प्रथमं पदं भवति पञ्चमीविभक्तेः एकवचनं भवति च इति अव्ययपदं भवति व्याख्याता कथयति आसूयुवपिरपि त्रपि चम् येषां समाहारद्वन्द्वः सम्यक् नाम आसूयुवपिरपि त्रपि चम् तस्मात् आसूयुवपिरपि त्रपि चमः काशिकायामत्र लपि इत्यपि धातुः दृश्यते आसूयुवपिरपि लपि त्रपि चमश्च इति अस्तु समीचीनं रुहलोर्णित् इत्यतः णिदित्यनुवर्तते धातोः प्रत्ययः परश्च एते च अत्र सम्बध्यन्ते सम्यक् तत्र ण्यदिति शेषः व्याख्यातः ण्यदिति शेषः नाम एभ्यः ण्यत् इति प्रत्ययः भवति कृत्यप्रत्ययः भावकर्मणोः अर्थयोः इति भावः क्रमशः उदाह्रियते शून्य आसाव्यम् इत्यस्ति खलु मूले उक्तवान् खलु शून्य तत्र शून्य अभिषवे इति धातोः ण्यत् भवति शून्यः धात्वादेशस्य इति कृत्वा सु इति अवशिष्यते तदेव व्याख्याता कथयति आङ् पूर्वस्य शून्यः ग्रहणमिति भावः एवं खलु अतः आ सु य
णित्वात् वृद्धिः नाम ण्यतः णित्वात् अचुण्यणित्यनेन वृद्धिः आसौ य आवादेशः आन्तो प्रत्ययतेन आसाव्य आसाव्यम् इति सम्यक् आसु इति सूत्रे यदुक्तं तस्य उदाहरणं दृष्टम् अग्रे यु इति अस्ति खलु युमिश्रणे नाम धातुः तस्मात् ण्यति परतः वृद्धौ आवादेशे च याव्यम् इति रूपं सिद्धं भवति आसु यु वपि वप एतस्मात् नाम तत्र इकानिर्देशः ण्यति परतः वप एतस्मात् ण्यति परतः उपधः वृद्धौ च सत्यां वाप्यं रपि एवं खलु वप वप नाम गत उदाहरणे वप इति धातोः अर्थः अस्माभिः ज्ञायते डुवप बीजसन्ताने रपि इत्यत्र रपव्यक्तायां वाचि एवं खलु इति धातुः भवति अतः अत्रापि ण्यति सति वृद्धौ च सत्यां राप्यं त्रपि त्रपूषलज्जायाम् इति धातुः खलु पठितः त्रपधातोः ण्यति सति त्राप्यम् उपधावृद्ध्यादिकं सर्वं द्रष्टव्यं ततः उक्तं वपिर्लपि त्रपि चमश्च चम धातुः एवं खलु चमु अदने अत्र आचाम्यम् इति मूले उदाहृतं दृश्यते आङ्गुसर्वपूर्व चमधातोः ण्यति सति उपधावृद्धौ च सत्याम् आचाम्यम् इति सिद्धि तत्र रूपम् सम्यक् ततः अस्मिन् सूत्रे एतावानेव विशेषः अग्रे अधुना अग्रिमं सूत्रं पश्यामः अग्रे सूत्रं वर्तते आनाय्यो नित्ये इति आनाय्यः अनित्ये आनाय्यः इति प्रथमान्तं पदं भवति अनित्ये अनित्येति सप्तम्यन्तं पदं भवति न नित्यम् अनित्यं तस्मिन् अनित्ये एवं खलु आम् व्याख्याता कथयति अनित्ये इति छेदः अग्रे कथयति दक्षिणाग्निविशेष एव इति मूले पश्यन्तु आङ् पूर्वात् नयतेः अर्थात् णीयप्रापण इति धातोः नयतेः ण्यत् आयादेशश्च निपात्यते इति सम्यक् तत्र आ नि ण्यत् आनीय वृद्धिः आनय्य इदानीम् ऐकारस्य स्थाने आयादेशविधानाय अस्माकं सविधे यत्किमपि सूत्रं नास्ति अतः प्रकृते तत्र अस्माभिः एतेनैव सूत्रेण निपातनवशात् आयादेशः क्रियते नाम आयादेशः निपात्यते तथा आ न आय य आनाय सम्यक् दक्षिणाग्निविशेष एव इदं व्याख्याता कथयति वार्तिकमिदं नाम वार्तिकार्थः अत्र उक्तः वर्तते दक्षिणाग्निविशेष एव इदं नाम दक्षिणाग्निविशेषः अयं कः आनाय्यः सहीति मूले पश्यन्तु स हि गार्ह्यपत्यादौ आनीयते अनित्यश्च व्याख्याता कथयति स हि नाम दक्षिणाग्निः हि अग्निहोत्रार्थम् अहरहः गार्हपत्यादेः प्रणीयते इत्यर्थः एतेन आङ्पूर्वकस्य नयतेरर्थः उक्तः अनित्यश्च सततम् अप्रज्वालनात्
नाम गार्हपत्यवत् नित्यधारणाभावादिति भावः। अग्नयः भवन्ति खलु, गार्हपत्याग्निः इत्यादयः। अयं तु आनाय्यः दक्षिणाग्निविशेषः वर्तते। तदाह सततम् अप्रज्वलनात् इति, नाम सततं धारणाभावादित्यर्थः। अग्रे कथयति, प्रणीतस्य दक्षिणाग्नेः तत्तत्कर्मणि समाप्ते लौकिकत्वम् उक्तं कल्पसूत्रेषु। अप्रवृत्ते कर्मणि लौकिकं सम्पद्यते इति, ततश्च पुनः पुनः प्रणयनात् अनित्यत्वं दक्षिणाग्नेः इति बोध्यं। पुनः पुनः सः ज्वाल्यते। गार्ह्यपत्याग्निः तु अखण्डाग्निः भवति इति भावः। अग्रे गच्छति, यद्यपि आहवनीयस्यापि पुनः पुनः प्रणयनमस्ति, तथापि दक्षिणाग्निविशेष एव इति वार्तिकान् नाहवनीयस्य ग्रहणम् इत्यर्थः। विशेषग्रहणान् नित्यधारणपक्षे दक्षिणाग्निरिह न गृह्यते इति सूचितम्। ग्रहणात् नित्यधारणपक्षे इदमुच्यमानमस्ति, दक्षिणाग्निः न इह गृह्यते इति सूचितम्। गतश्रियां दक्षिणाग्नेः अपि नित्यधार्यत्वात्, गतश्रियो नित्यधार्या अग्नयः इति वचनादित्यलं पल्लवितेन। एवं तत्र यागादिविधाने धर्मशास्त्रादिषु अथवा यागशास्त्रादिषु ब्राह्मणारण्यकादिषु अग्निभेदाः उक्ताः सन्ति। तेषु अग्निभेदेषु प्रकृते दक्षिणाग्निविशेषः एव अयम् अग्निः यः आनाय्यपदवाच्यः वर्तते इति आहत्य प्रकृतप्रसङ्गे अभिप्रायो भवति इति भावः। समीचीनम्। अग्रे व्याख्याता कथयति, वैश्यकुलात् आनीति मूले पश्यन्तु। आनेयो अन्यः घटादिः, आनेयः अन्यः एवं खलु। अत्र तु अजन्तलक्षणः यदेव भवति, एवं खलु। वैश्यकुलाद् आनीतः दक्षिणाग्निश्च इति, दक्षिणाग्निः अपि भवितुमर्हति इति भावः। व्याख्याता कथयति, दक्षिणाग्निं प्रकृत्यै हि श्रूयते, आहरः एव एनं वैश्यकुलात् आहरन् इति, तथाविधदक्षिणाग्नौ वाच्य आनयशब्द एव इति भावः। तदपि तत्र वैश्यकुलात् आनीतः दक्षिणाग्निः इत्येतस्मिन् अर्थे अपि च आनेयः अन्यः घटादिः, नाम घटादिः अपि यदि भवति तदापि तत्र आनेयः इत्येव उच्यते इति भावः। आनेयः अन्यः घटादिः अथवा वैश्यकुलात् आनीतः दक्षिणाग्निः इति वा तत्र अर्थः भवति। आनेयशब्दस्य, आनाय्यशब्दस्य तु गार्ह्यपत्याद् आनीयते अनित्यश्च सततम् अप्रज्वलनात्, कः दक्षिणाग्निविशेषः सः भिन्नः, तस्मिन् अर्थे तु तत्र आनाय्य इति निपातनमेव अवगन्तव्यम् इति भावः। आहत्य भेदः अवगतः खलु। अग्नेः प्रकारत्रयं भवति, गार्हपत्याग्निः, आहवनीयाग्निः, दक्षिणाग्निः इति भावः। सम्यक्। तत्र तु यत् निपातनम् अनित्ये दाक्षिणाग्न्यर्थे क्रियते, दक्षिणाग्न्यर्थे क्रियते। यतु नित्यात् गार्हपत्याग्निरूपः वैश्यकुलात्, नाम नित्यः गार्ह्यपत्याग्निरूपः वैश्यकुलात् आनीयते, सः तु दक्षिणाग्निः इत्युच्यते। नाम सः तु आनेयः इति उच्यते, आनेयः दक्षिणाग्निः। यः तु अनित्यः सः आनाय्यः दक्षिणाग्निः इति उच्यते। नाम दक्षिणाग्नावपि नित्यानित्यत्वभेदः वर्तते। अनित्यत्वञ्च यदा विवक्षितं भवति, यस्य दक्षिणाग्नेः विवक्षितं भवति, तत्र तु आनाय्यः इत्येव प्रयोक्तव्यम् इति भावः। एवं खलु।
इति अत्रत्यः कश्चन विशेषः भवति। अस्तु, अग्रिमं सूत्रम् अधुना पश्यामः। प्रणाय्यो सम्मतौ इत्यस्ति। प्रणाय्यः इति प्रथमान्तं पदं भवति। सम्मत असम्मतौ इति च सप्तम्यन्तं पदं भवति। न सम्मतिः असम्मतिः, तस्मिन् असम्मतौ एवं सप्तम्यन्ततया इदमत्र प्रयुज्यते। सम्यक्। सूत्रस्य अर्थं कथयति व्याख्याता। असम्मतौ गम्यमानायां प्रणाय्य इति निपात्यते। अग्रे च कथयति, तत्र असम्मतिशब्दैकदेशं सम्मतिशब्दं विवृणोति। सम्मतिः प्रीतिविषयीभवनमिति मूले कथयति। सम्मतिः प्रीतिविषयीभवनं कर्मव्यापारः इति। नाम प्रीतिविषयः गम्यमानः वर्तते, अतः प्रीतिविषये गम्यमाने सति कर्मणि निष्ठा या भवति सा सम्मतिः इत्युच्यते। अग्रे कथयति, तच्च कर्मनिष्ठम् इत्यत आह व्याख्याता कथयति कर्मव्यापार इति। तथेति मूले उक्तं खलु किं, तथा भोगेषु आदरोऽपि सम्मतिः। भोगेषु सुखदुःखानुभवेषु आसक्तिरपि सम्मतिरित्यर्थः। एवंविधः सम्मतिर्न भवतीति असम्मतिः इति फलितम्। एवं खलु। प्रणयश्चोरः इत्युच्यते। कोऽर्थः? व्याख्याता कथयति आदौ ण्यतिवृद्धौ आयादेशः। अर्थः कः? मूले उक्तः अस्ति प्रीत्यनर्हः इत्यर्थः। चोरः प्रीत्यनर्हः भवति, प्रणाय्यः भवति इति भावः। एवं खलु। अग्रे कथयति प्रणाय्योऽन्ते वासी विरक्तः इत्यर्थः। अत्रापि तदेव, नाम असम्मत्यर्थः एव अस्ति अत्र। विरक्तः इत्यर्थः, नाम अन्तेवासी विरक्तः भवति। अन्तेवासी नाम शिष्यः इति भावः। विरक्तः भवति, नाम अध्ययने एव तस्य रक्तिः, न तु अन्यत्र। एवं खलु। अग्रे कथयति प्रणयोऽन्यः। प्रणयस्तु भिन्नः भवति। सम्मत्यर्थे सम्मति अर्थः यत्र भवति, एवं खलु, न तु असम्मति अर्थः। सम्मत्यर्थे तु तत्र प्रणय्यशब्दः न भवति, वा न वा? नी धातोः अत्र ण्यत् नोच्यते। यदि सम्मत्यर्थः भवति तत्र नी धातोः यदेव भवति, अतः प्रणयः इति रूपं तत्र सिद्धं भवति इति भावः। इति अयं विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। तत्र कथयति पाय्यसान्नाय्य। व्याख्याता कथयति मूले सूत्रं पठनीयम् अस्माभिः। पाय्यसान्नाय्यनिकाय्यधाय्यामान हविरनिवाससामिधेनीषु इति। पाय्यसान्नाय्यनिकाय्यधाय्याः प्रथमाविभक्तेः बहुवचनान्तमिदं भवति। मानहविरनिवाससामिधेनीषु इति च सप्तमीविभक्तेः बहुवचनान्तं भवति। व्याख्याता कथयति पाय्यसान्नाय्यनिकाय्यधाय्य येषां द्वन्द्वात् प्रथमा बहुवचनं। कः द्वन्द्वः भवति? इतरेतरयोगद्वन्द्वः भवति। अग्रे च कथयति मानः हविः निवासः सामिधेनी येषां द्वन्द्वात् सप्तमी। अत्रापि इतरेतरयोगद्वन्द्वः भवति। सप्तमीविभक्तेः बहुवचनम् अत्र इदं भवति। कोऽर्थः? मानादिषु कथयन्नस्ति खलु, मानादिषु गम्येषु क्रमात् पाय्यादयो निपात्यन्ते। मानादयः मान हविः निवास सामिधेनि एते चत्वारः अर्थाः उक्ताः खलु। एतेषु चतुर्षु अर्थेषु क्रमशः पाय्यः सान्नाय्यः निकाय्यः धाय्यः एते चत्वारः निपात्यन्ते इति भावः।
एवं खलु। ततः मानं शब्दस्य अर्थः उच्यते आदौ मूले। मीयते अनेन इति, मीयते अनेन पाय्यं मानं, मीयते अनेन नाम मानार्थे गम्यमाने पाय्यते शब्दः निपात्यते खलु इति। व्याख्याता कथयति मा धातोः करणे णित् बाहुलकात्, सम्यक्। धात्वादेः मकारस्य पत्वञ्च निपात्यते खलु। मकारस्य स्थाने धातोः आदौ यः मकारः अस्ति तस्य स्थाने पकारादेशः च निपात्यते। मा या एवं खलु। एतत्तु निपातितं, परन्तु अन्यत् किम्? अत्र एकः एव यकारः, ण्यतः यकारः तु सम्यक्, परन्तु अन्योपि एकः यकारः वर्तते खलु खलु। न न अग्रे उच्यमानमस्ति मूले पश्यन्तु। ण्यत् धात्वादेः पत्वञ्च आतो युक् इति युक्, आतो युक् चण् कृतोः इत्यनेन प्रकृते युक् च भवति इति भावः। एवं खलु। अतः पाय्या इति सिद्धं भवति। तर्हि मीयते अनेन इति पाय्यं मानं, न तु माय्यं मानम्। अत्र विशेषः अस्ति। मकारस्य स्थाने धातोः आदौ स्थितस्य मकारस्य स्थाने पकारादेशो भवति इति भावः। सम्यक्। आत इति मूले उक्तं खलु। आतो युक् इति युक्, आत् तत् ण्यति मीनादिविनोदिदीङान् ल्यपि च इति आत्वे आत्वमपि भवति, एवं खलु। परन्तु आत्वं तु पूर्वमेव सिद्धमस्ति खलु। आत्वे कृते आतो युक् इति भावः। तर्हि प्रकृते पर्जन्यवल्लक्षणप्रवृत्त्या एव आत्वं भवेत् वा इति, वा न वा? यतः अन्यथा आकारः पूर्वमेव खलु अस्ति तत्र इति भावः। अस्तु, आतो युक् इति भावः अस्तु। ण्यदिति, ण्यत् क्व उक्तम् अग्रे? ण्यदिति सम्पूर्वात् नी धातोः कर्मणि निपात्यते इत्यर्थः। तत् अग्रे पृष्ठे कृत्वा वदन्नस्ति वा ग्रन्थकारः इति भाति मा। मूले तु अयं क्रमः नास्ति। अथवा अग्रे ण्यदादेशः समो दीर्घश्च निपात्यते इत्येतस्मिन् विषये तु न खलु उच्यमानमस्ति। सम्परिपूर्व आमां सत्यं सत्यं, सान्नाय्य इत्येतस्मिन् विषये इदम् उच्यमानमस्ति इदानीम् अग्रे, एवं खलु। अस्तु, पश्यामः मूले किमुक्तं। सम्यक् नीयते, सम्यक्तया नीयते, होमार्थम् अग्निं प्रतीति। सम्यक् नीयते होमार्थम् अग्निं प्रति इति सान्नाय्यं हविर्विशेषः। पाय्यं तु मानं भवति। द्वितीयः अर्थः कः अस्ति सूत्रे? हविः इति अस्ति खलु। तस्मिन् अर्थे अस्माभिः सान्नाय्यशब्दः साधनीयः वर्तते, यः निपातितः अस्ति। निपातितः तथापि साधनीयः नाम अत्र किं किं निपातितः इति ज्ञातव्यं वर्तते इति भावः। एवं खलु। तत्र कथयति सान्नाय्यं हविर्विशेषः ण्यत् आयादेशः उपपूर्वकात् नी धातुः भवति खलु। ततः ण्यत् समनी या णित्वात् वृद्धिः समनै या आयादेशः न प्राप्तः अतः निपात्यते। समो दीर्घश्च निपात्यते। सम् इत्यत्र सकारोत्तरवर्ति यः अकारः तस्य दीर्घादेशः क्रियते। व्याख्याता तत्सर्वं कथयन्नस्ति। सम्पूर्वात् नी धातोः कर्मणि निपात्यते इत्यर्थः। आयादेशः च आयादेशः इति सन्नी या इति स्थिते आयादेशो निपात्यते इत्यन्वयः। सम्यक् इत्युच्यते। ततः आम् निकाय्य शब्दः अपि साधितः। इदानीमग्रे पाय्यसान्नाय्यशब्दः अपि साधितः। तृतीयः शब्दः द्रष्टव्यः निकाय्य। कस्मिन् अर्थे?
निवासार्थे मानार्थे पाय्य इति दृष्टः, हविरर्थे सान्नाय्य इति दृष्टः। इदानीं निवासार्थे निकाय्यशब्दः साध्यः वर्तते। सम्यक् कथयति अग्रे। निवास इति कुसूलादिः, परन्तु ततः पूर्वं किमुच्यते? निचीयते अस्मिन् धान्यादिकं निकाय्यो निवासः। एवं खलु? यस्मिन् धान्यादिकं निचीयते, नाम सङ्ग्रहः क्रियते यस्मिन्। एवं खलु? सः निकाय्यः इत्युच्यते। मूले पश्यामः, निचीयते अस्मिन् धान्यादिकं निकाय्यो निवासः। अधिकरणे ण्यत् निवासः इति व्याख्याता कथयति कुसूलादिः इत्यर्थः। नाम यत्र धान्यस्य सञ्चयः क्रियते कुसूल् इत्युच्यते। अधिकरणे इति कथयति। चीयधातोः अधिकरणे ण्यन्निपात्यते इत्यन्वयः। आयादेशोऽपि आयति कथयति। अचपरकत्वाभावात् आयादेशः अप्राप्तः केन? एचो यवायावः इत्यनेन निपात्यते इत्यन्वयः। निपात्यते कुत्वञ्च। एवं खलु? तत्र नि उपसर्गपूर्वकात् ची धातुः खलु स्वीक्रियते तत्र अस्माभिः। नि चै चकारः, नाम ची इति धातोः यः चकारः अस्ति तस्य चकारस्थाने ककारः भवति इति भावः। नि कै य आयादेशः, निकाय य निकाय्य इति सिद्ध्यति इति भावः। एवं खलु इति विशेषः। अग्रे धीयते अनया समित् इति धाय्यारिक्। एवं खलु? नाम स्थापनं क्रियते यया ऋचा, येन ऋग्मन्त्रेण, तादृशी एषा ऋक् धाय्या भवति इति भावः। व्याख्याता कथयति धा धातोः करणेण्यति का स्थितिः जायते? धा य आयादेशः निपात्यते। एवं खलु? ण्यति सति आयादेशः कस्य निपातनीयः? प्रकृते तु वयं धा इति धातुमेव खलु स्वीकुर्मः। आयादेशापेक्षया युगागमः अत्र वक्तव्यः वा इति भाति। व्याख्याता पुनः समग्रं पठामः व्याख्यातारं। धा धातोः करणेण्यति आयादेशो निपात्यते इति भावः। अपि च अयं धाय्या इति सामिधेनिषु अर्थेषु सामिधेन्यर्थे इदं निपात्यमानमस्ति इत्यपि न विस्मर्तव्यम्। एवं खलु? तर्हि सामिधेनि नाम का तत् कथयति। सामिधेन्यो नाम समिदाधानार्था ऋग्विशेषाः इति बुद्धौ स्थापनीयम्। उद्ग्रन्थानां पठनवेलायाम् इदं प्रयोजनाय भवति। एवं खलु? नाम समिधाम् आधानार्थं ये ऋग्मन्त्रविशेषाः उच्यन्ते ते सामिधेन्यः इत्युच्यन्ते। अतः इमाः ऋचः धाय्याः अथवा एषा ऋक् धाय्या वर्तते इति। अतः आयादेशः यदुच्यते तत्तु चिन्तनीयम्। युग् एव वरम् इति भाति। व्याख्याता अग्रे कथयति तत्र समिध्यमानो अध्वरे इति ऋचः उपरि प्रक्षेप्य पृथुपाजा अमर्त्यः इत्याद्या ऋक् प्रसिद्धा। नाम इमाः ऋचः तत्र सामिधेन्यः ऋचः इति प्रसिद्धाः वर्तन्ते इति उच्यते। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे उपस्थिताः भवामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैरुण्णैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र कृदन्ते कृत्यप्रकरणस्यास्य नवम एष पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।